ॐ गणानात्वा गणपति हवामहे कवि कवीनामुपम स्रवस्तमं ज्येष्ठराजं ब्रह्मनाम ब्रह्मनस्पत आनः श्रणोति विसीद साधनम् ॐ यज्ञेन यज्ञमयदन्त दीवास्ताणि धर्माणि प्रथमाण्यासन तिह नाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः ॐ राजाधिराजाय प्रसह्यसाहिने नमो वयम् वैश्रवणाय कुर्महे समे कामान काम कामाय मह्यम् कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ट्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यायी स्यात् सार्वभौमः सार्वायुषः आन्तादापरार्धात् पृथिव्ये समुद्रपर्यन्तया एकराळीति तदप्येषः श्लोको विगीतो मरुतः परिवेष्टारो मरुतस्य वसनगृहे आविक्षितस्य कामप्रेर्विश्वे देवाः सभासदिति